ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टनवतितमं दशकम्। निष्कलब्रह्मोपासनावर्णनम्। यस्मिन्नेतद्विभातै यत इदमभवद् येन छेदयेतत् योऽस्माद् उत्तीर्णरूपः खलु सकलमिदं भासितै यस्य भासा यो वाचान् दूरदूरे पुनरपि मनसा यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। जन्माथो कर्मनाम स्फुटमिह गुणदोषादिकौ वा न यस्मिन् लोकानामूतये यस् स्वयमनुभजते तानि मायानुसारी बिभ्रच्छक्तिररूपोऽपि च बहुतररूपोऽवभात्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। नोतिर्यञ्चन्नमर्त्यन्न च सुरमसुरन्न स्त्रियन्नो पुमांसं न द्रव्यं कर्म जातिं गुणमपि सदसत्त्वापि ते रूपमाहुः शिष्टै यत्स्यान्निषेधे सति निगमशतैर्लक्षणा वृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। मायायां बिम्बितस्त्वं सृजसि महदहङ्कारतन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैरपि सकलजगत्स्वप्नसङ्कल्पकल्पं भूयः संहृत्य सर्वं कमट इव पदान् यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। शब्दब्रह्मेति कर्मेत्यनुरिति भगवन् काल इत्यालपन्ति त्वामेकौ विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानम् वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभितं तत्तु तत्त्वं प्रेक्षात्मात्रेण मूल प्रकृति विकृतिकृत् कृष्ण तस्मै नमस्ते। सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्य रूपा दत्ते या सावविद्या गुणफणिमतिवद् विश्वदृश्यावभासं विद्या त्वं सैव याता श्रुतिवचनलवैर्यत्कृपास्यन्द लाभे संसारारण्यसद्यस्तृटनपरशुतामेति तस्मै नमस्ते। भूषासु स्वर्णबद्ध्वा जगति घटशरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते स्वप्नद्रष्टुप्रबोधेतिमिरलयविधौ जीर्णरञ्जोश्च यद्वद्विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते।
यद्भीत्योधेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीताः पद्मजात्याः पुनरुचितबलिना हरन्तेऽनुकालं येनैवारोपिताः प्राङ्निजपदमपि ते च्यावितारश्च पश्चात् तस्मै विश्वन्नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामम् त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं त्रिशानामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपम् तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वम् त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदैर्भजे त्वां सत्यं शुद्धौ विशुद्धं जयति तव वपुर्नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधिमहिमोल्लासि निर्लीनमन्तर्निस्सङ्गानां मुनीनां निरुपमपरमानन्दसान्द्रप्रकाशम् दुर्वारं द्वादशारं त्रिशतपरिमिलत्षष्टिपर्वाभिवीतं सम्भ्राम्यत्क्रूरवेगं क्षणमनुजगदाच्छिद्य सन्धावमानं चक्रन्ते कालरूपौ व्यथयतु न तु मां त्वत्पदैकावलम्बम् विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघा ते श्रीमन्नारायणीये निष्कलब्रह्मोपासनावर्णनं नाम अष्टनवतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।